मातृदेवो भव पितृदेवो भव आचार्य देवो भव अतिथि देवो भव वेलकम बैक टू इंग्लिश कृष्णा वीडियो सीरीज दिस इज अ बर्थडे स्पेशल सो आई एम सेलिब्रेटिंग माय बर्थडे ऑन जुलाई 9th सो इन दिस वीडियो आई एम गोइंग टू चैंट विष्णु सहस्रनामम द नेक्स्ट वीडियो विल बी द इंग्लिश वर्जन ऑफ विष्णु सहस्रनामम So I have three requests for you. Number one, please listen to this video till the end because this is powerful. Vishnu Sahasranamam is powerful and useful. And number two, subscribe to the channel and to the channel Radha Krishna Molluru, this one. And number three, like the video. So before I start Vishnu Sahasranamam, I would like to mention the basic things, I mean the minimum things that one needs to perform in celebration of a birthday. One needs to wake up early in the morning. Second one, one needs to take shower bath. Third one needs to take blessings from parents. So these are the fundamental three important things one needs to do on a birthday, on his or her birthday. So after that, one can do any good thing, any number of good things. Right, so now, and one more thing I wanted to mention in this situation, in this case, is Vishnu Sahasranamam is the 1000 names of Lord Vishnu. So these names can very well be used to name newborn baby boys. So those who want to name newborn baby boys, they can very well listen to or chant Vishnu Sahasranamam so they can get a suitable name for their child. So let's start Vishnu Sahasranamam. Suklam Varadharam Vishnum Sasivarnam Chaturbhujam Prasannavadanam Dhyayet Sarva Vighnopasantaye Vyasam Vasishtha Naptaram Sekte Pautramakalmasham Parasaratmajam Vande Sukatatam Taponidhim Vyasaya Vishnu Rupaya Vyasa Rupaya Vishnave नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ओं नमो विष्णवे प्रभविष्णवे श्रीवैशंपायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वसः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुः मानवाः शुभं को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन् मुच्यते जन्तुः जन्मसंसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्तं नमस्यश्च यजमानः तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवं येष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्याः पुण्डरीकाक्ष्यं स्तवैरर्चेन्नरस्तदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्ययः पिताः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रणयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नामसहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विष्णोर्नामसहस्रस्य वेदव्यासो महान् ऋषिः छन्दोऽनुष्ठुप् तथा देवो भगवान् देवकीसुतः
अमृतांशूद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामाहृदयं तस्य सान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरं अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्री विष्णोर्दिव्य सहस्रनाम स्तोत्र महामंत्रस्य श्री वेदव्यासो भगवान ऋषिः अनुष्टुप् छन्दः श्री महाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजं देवकी नंदन सृष्टेति शक्तिः उद्भव क्षोभणो देवैति परमो मंत्रः शङ्खभृन्नन्दकी चक्रीति कीलकं साङ्गधन्वागदाधर इत्यर्थम् रथांगपाणि रक्षोभ्य इति नेत्रं त्रिसामासामगस्सेमेति कवचं आनंदं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्री विश्वरूप इति ध्यानं श्री महाविष्णु प्रीत्यर्थे श्री महाविष्णु सहस्रनाम स्तोत्र जपे विनियोगः। ध्यानम् क्षीरोदन्व प्रदेशे शुचिमणि विलसत् सैकते मौक्तिकानां माला क्लुप्तासनस्थस्फटिकमणि निभाई मौक्तिकैः मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैः उपरि विरचितैः मुक्तपीयूषवर्षैः आनन्दीनः पुनीयात् अरिनळिनगदाशङ्खपाणि मुकुन्दः भूः पादौ यस्य नाभिः व्येदसुरनिलः चन्द्रसूर्यौ च नेत्रे कर्णावासाशिरोद्यौ मुखमपि दहनो यस्य वासोऽयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिहृद्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघस्यामं पीतकौसेयवासं श्रीवत्सांकं कौस्तुभो भासितांगं पुण्योपेतं पुंडरीकायताक्षं विष्णुं वंदे सर्वलोकैकनाथं। नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ओं नमो विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षम् अलङ्कृतं चन्द्रारणं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णु वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वर नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तम सर्वः सर्वशिवस्थाणुः भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूस्यम्भुरादित्यपुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्त्वष्टास्थविष्टस्थविरोध्रुवः अग्राह्यस्याश्वितकृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्त्रिककुम्भामः पवित्रम्।